श्री परमात्मने नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमहापुराणम् अथ दशमस्कन्धः पूर्वार्धः। अथ प्रथमोऽध्यायः। श्रीकृष्णावतारोपक्रमः। देवकी वसुदेवयोः विवाहः। कंसेन देवक्याः षट्पुत्राणां वधः। राजोवाच कथितो वंशविस्तारो भवता सोमसूर्ययोः राज्ञाञ्चोभयवंश्यानां चरितं परमाद्भुतं यदोश्चधर्मशीलस्य नितरां मुनिसत्तमा तत्रांशेनावतीर्णस्य विष्णोर्वीर्याणि शंसनः अवतीर्य यदोर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तरात्। निवृत्ततर्षैरुपगीयमानात् भवौषधात् श्रोत्रमनोभिरामात् क उत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात्। पितामहा मे समरे मरञ्जयैः देवव्रताद्यातिरथैर्तिमिङ्गिलैः दुरत्ययं कौरवसैन्यसागरं कृत्वा तरन् वत्सपदं स्मयत्प्लवाः। द्रौण्यस्त्रविप्लुष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां जुगोपकुक्षिङ्गत आत्तचक्रो मातुश्चमेयः शरणं गतायाः वीर्याणि तस्याखिलदेहभाजाम् अन्तर्बहिः पूरुषकालरूपैः प्रयच्छतो मृत्युमुतामृतं च मायामनुष्यस्य वदस्व विद्वन्। रोहिण्यास्तनयः प्रोक्तो रामः सङ्कर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना कस्मान्मुकुन्दो भगवान् पितुर्गेहाद्व्रजं गतः क्व वा संज्ञातिभिः सार्धं कृतवान् सात्वतां पतिः व्रजे वसन् किमकरोत् मधुपुर्यां च केशवः भ्रातरं चावधीत् कंसं मातुरद्धातदर्हणं देहं मानुषमाश्रित्य कतिवर्षाणि वृष्णिभिः यदुपुर्यां सहावात्सीत् पत्न्यः कत्यभवन् प्रभोः एतदन्यच्च सर्वं मे मुने कृष्णविचेष्टितं वक्तुमर्हसि सर्वज्ञ श्रद्दधानाय विस्तृतं नैषाति दुस्सहा क्षुन्मां त्यक्तोदमपि बाधते पिबन्तं त्वन्मुखाम्भोजच्युतं हरिकथामृतं। सूत उवाच एवं निशम्य भृगुनन्दन साधुवादं वैयासकिः स भगवानथ विष्णुरातं प्रत्यर्च्य कृष्णचरितं कलिकल्मषघ्नं व्याहर्तुमारभत भागवत प्रधानः। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राधे राधे। एतत् फलं सर्वं श्रीकृष्णार्पणमस्तु।